दशकं 25 महासरस्वती अवतारं सुम्बादिवतम्। अतामरा शत्रुविनाशतृप्ताः चिराय भक्त्या भवतीं भजन्तः मन्दी भवद्भक्तिहृदक्रमेण पुनश्च दैत्याभिभवं समीयुः। सुम्बो निसुम्बच्च सहोदरौ स्वैः प्रासादितात् पद्मभवात् तपोभिः स्त्रीमात्रवध्यध्वमवाप्य देवान् जित्वा रनेत्यूषतुरैन्द्रलोकम्। पृष्ठश्रियस्ते तु गुरूपदेशात् हिमाद्रिमाप्तानुनुवुः सुरास्त्वां तेषां पुरच्छात्रिसुधा विरासीत् स्नातुं गता सा किल देवनद्यां। दत्ते खगोषात् त्वमजा प्रजाता यतः प्रसिद्धा खलु कौशिकीति महासरस्वत्यभितां ददाना त्वं राज्यसी शक्तिरितीर्यसे च। या देवी सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। हिमाद्रिशृङ्गेषु मनोहराङ्गी सिंहादिरूढा मृदुगानलोला श्रोत्राणि नेत्राण्यपि देहभाजां चकर्षिताष्टादश बाहुयुक्ता विज्ञाय सुम्बः किल दूतवाक्यात् त्वां मोहनाङ्गीं दयितां चिकीर्षुः। त्वदन्तिके प्रेषयति स्म दूतान् एकैकशस्निग्धवचो विलासान् त्वां प्राप्यते कालिकया समेताम् एकैकशः सुम्बगुणान् प्रभाष्य पत्नी भवास्येति कृतोपदेशाः तत्प्रातिकूल्यात् कुपिता बभूवुः। सुम्बाज्ञया धूम्रविलोचनाख्यो रनोत्यतः कालिकया हतोऽभूत् चण्डं च मुण्डं च निहत्य काली त्वत्पालजातरुधिरं बभौ च चामुण्डिकेति प्रतिता ततः सा त्वां रक्तबीजोदयुत्सुराभ। यत्रक्तबिन्दूत्पवरक्तबीजसंकै जगद्व्याप्तमभूतशेषं ब्रह्मेन्द्रपाशादिकदेवशक्तिकोट्योरनं चक्रुररादिसंगैः तत्सङ्गरं वर्णयितुं न शक्तः सहस्रजिह्वोऽपि पुनः किमन्ये। रनेति घोरे विवृताननासा काली स्वजिह्वां खलु चालयन्ती त्वच्छस्त्रकृत्ता किल रक्तबीजरक्तं बभौ कर्जनभीतदैत्या। त्वया सुम्बस्य शिरो निकृत्तं सुम्बस्य तत्कालिकयापि चान्ते अन्ये सुरास्त्वां शिरसा प्रणम्य पाताళमापोस्त्वदनुग्रहेण हतेषु देवारिपुषु प्रणम्य त्वां तुष्टुवुः स्वर्गमकुः पुनश्च ते पूर्ववद्यज्ञहविर्हरन्तो भूमाववर्षन् जगृसुश्च मर्त्याः। मातर्मदीये हृति सन्दितं बदर्पा विमानात्यसुरा बलिष्ठाः निहत्य तान् देह्य भयं सुखं च त्वमेव माता मम ते नमोऽस्तु। या कुन्तेन्दु तुषारहारतवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्कर प्रभृतिभिः देवैः सता पूजिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा। ॐ श्रीमात्रे नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते।